सर्वेश्वरस्य दर्शनम्। दृढव्रती त्रिविक्रमः पुनरपि वृक्षस्य समीपं गत्वा वृक्षम् आरुह्य शाखायां लम्बमानं शवं स्कन्धे आरोप्य अधः आगतवान्। ततः यथा पूर्वं मौनेन श्मशानाभिमुखं प्रस्थितवान् च। तदा शवान्तर्गतः वेतालः अवदत्, अये राजन्, भवादृशः दृढवती कठिनपरिश्रमी च प्रपञ्चे बहु विरलः इति अहं चिन्तयामि। परन्तु तेषु अपि केचन विवेचनरहिताः तात्कालिकभावोद्वेगिनः च भवन्ति। ये तान् अपेक्षितवन्तः तान् एव आश्रित्य आत्मगौरवरहिततया व्यवहरन्ति ते क्वचित्। एतत् न केवलं पराक्रमिणां वीराणां च विषये, अपि तु भावनालोके विहरतां कवीनां विषये अपि अन्वितं भवति। एतस्मिन् विषये भवतः जागरणाय कलाधरकवेः कथां श्रावयामि। श्रमस्य विस्मरणार्थं तां शृण्वन् गच्छतु इति। ततः वेतालेन कथा आरब्धा। पुरा विजयपुरस्य राजास्थाने सर्वेश्वरः नाम कश्चित् कविपुङ्गवः आसीत्। सः सकलशास्त्रेषु अपि पारङ्गतः आसीत्। 18 पुराणेषु अपि पाण्डित्यं सम्पादितवान् आसीत् सः। वेदोपनिषदां सारग्राही अपि आसीत् सः। तस्मात् तेन रच्यमानानि काव्यानि सारगर्भितानि, भावगर्भितानि, रसयुक्तानि च भवन्ति स्म। राजा तस्य एतान् विशेषगुणान् ज्ञात्वा तस्मै अनेकान् अधिकारान् दत्तवान् आसीत्। सर्वेश्वरस्य वचने राज्ञः अधिकविश्वासः इति कारणतः बहवः जनाः तस्य द्वारा बहुप्रयोजनानि प्राप्नुवन्ति स्म। अतः सामान्यजनानाम् एतस्य दर्शनम् अपि राजदर्शनम् इव दुर्लभम् आसीत्। तस्मिन् देशे एव जयपुरनामके ग्रामे कलाधरः नाम कश्चित् तरुणः आसीत्। साहित्यविषये तस्य महती अभिरुचिः आसीत्। बाल्यात् एव बहूनां महाकविनां काव्यानि पठितवान् आसीत् सः। एवं पठनसमये स्फूर्त्या श्लोकान् अपि रचयति स्म सः। ज्येष्ठानां पुरतः पठति स्म अपि। एकदा तस्य ग्रामम् आगतः कश्चित् महाकविः तस्य कवितां श्रुत्वा, वत्स, भवान् आजन्मकविः अस्ति, सम्यक् अभ्यासं करोतु, ततः भवान् विश्वविख्यातः भविष्यति इति आशीर्वादं कृत्वा गतवान्। तदारभ्य कलाधरः इतोप्यधिकश्रद्धया अभ्यासं कर्तुम् उद्युक्तः अभवत्। आरम्भदिनेषु यः लघून् श्लोकान् लिखन् आसीत् सः एव 20तमे वयसि एव 3 महाग्रन्थान् रचितवान्। तान् श्रुत्वा श्रोतारः सर्वेपि आनन्दतुन्दिलाः भवन्ति स्म। तेषु केचन, भवान् साक्षात् सरस्वतीपुत्रः एव, एकदा भवान् विजयपुरस्य सर्वेश्वराय भवतः काव्यानि दर्शयतु, तदा भवतः पाण्डित्यं जनैः अभिज्ञातं भविष्यति इति सूचितवन्तः। एतत् अङ्गीकुर्वन् कलाधरः कदाचित् स्वकाव्यानि स्वीकृत्य विजयपुरं गतवान्। सर्वेश्वरस्य दर्शनार्थं यदा सः तस्य गृहं गतवान् तदा गृहरक्षकः एतम् उद्दिश्य, भवता यत् वक्तव्यम् अस्ति तं मां वदतु, अहं तत् सर्वेश्वरवर्यं वदामि इति उक्तवान्। कलाधरः कागदस्य उपरि स्वरचितकाव्येषु चितानि कानिचन पद्यानि लिखित्वा रक्षकस्य हस्ते दत्त्वा, एतेषां विषये सर्वेश्वरवर्यस्य अभिप्रायं ज्ञातुम् इच्छामि इति उक्तवान्।
रक्षकः एतेन दत्तं कागदं स्वीकृत्य आश्चर्येण कलाधरं दृष्ट्वा एतावदेव वा? अन्यत् किमपि न आवश्यकं वा? सर्वेश्वरवर्यः मृदुहृदयी उदारः च अस्ति। भवान् यत् साहाय्यम् इच्छति तत् करोति सः इति उक्तवान्। तदा कलाधरः उक्तवान्, अन्यविधस्य साहाय्यस्य आवश्यकता नास्ति मम इति। रक्षकः अन्तः गत्वा कलाधरस्य विषयं सर्वेश्वरम् उक्तवान्। तदा सर्वेश्वरं परितः बहवः जनाः आसन्। अतः सः रक्षकेण आनीतानि पत्राणि शिष्याय दत्त्वा एतानि पठित्वा भवतः अभिप्रायं लिखतु, अहं हस्ताङ्कनं करिष्यामि इति उक्तवान्। शिष्यः पद्यानि श्रद्धया पठित्वा, गुरुदेव, एतानि पद्यानि असाधारणानि सन्ति। तं कविं भवतः दर्शनार्थम् अन्तः आह्वयामि किम् इति पृष्टवान्। इदानीम् एव अन्तः बहुजनाः सन्ति। सः कविः केवलं मम अभिप्रायं पृष्टवान् अस्ति। यत् सः पृष्टवान् तद् दत्त्वा प्रेषयाम इति उक्तवान् सर्वेश्वरः। शिष्यः स्वस्य अभिप्रायम् एकस्मिन् पत्रे लिखित्वा सर्वेश्वराय दत्तवान्। सर्वेश्वरः तस्मिन् हस्ताङ्कनं कृत्वा रक्षकाय दत्तवान्। रक्षकः तत् आनीय कलाधराय दत्तवान्। आह्वानं न लब्धम् इति खिन्नः कलाधरः ततः प्रतिगतवान्। एवमेव केचन मासाः अतीताः। सर्वेश्वरः राज्ञः कार्यार्थं देशसञ्चारम् आरब्धवान्। एकदा सः जयपुरं गतवान्। तस्य आगमनं साधारणविषयः न आसीत्। गजे उपविश्य परिवारजनैः सह वैभवेन आगतवान् सर्वेश्वरः। तेषां सर्वेषां कृते अपि तस्य ग्रामस्य प्रमुखः वैभवपूर्णां वसतिव्यवस्थां कृतवान् आसीत्। सर्वेश्वरः तस्मिन् ग्रामे दिनद्वयं यावत् स्थितवान्। प्रथमदिने ग्रामस्य बहुजनाः एकैकशः आगत्य स्वसमस्याः निवेदितवन्तः। ग्रामप्रमुखः सर्वेश्वरम् उद्दिश्य, स्वामिन्, अस्माकं ग्रामजनानां समस्याः सर्वाः भवान् ज्ञातवान् खलु? एतासां समस्यानां परिहारार्थं योग्या आर्थिकव्यवस्था भवता करणीया इति निवेदितवान्। मम वचनविषये राज्ञः बहु गौरवम् अस्ति। निश्चयेन अहं प्रयत्नं करिष्यामि। श्वः भवतः ग्रामदर्शनार्थं व्यवस्थां करोतु तावत् इति उक्तवान् सर्वेश्वरः। अनन्तरदिने ग्रामं द्रष्टुं प्रस्थितवान् सर्वेश्वरः। ग्रामस्थाः तस्य दर्शनार्थं गणशः आगतवन्तः। तेषां निग्रहणम् एव कष्टाय जातम्। ये तस्य दर्शनम् इष्टवन्तः ते सर्वे तदीयं दर्शनं प्राप्तुं न शक्तवन्तः। मध्याह्नात् पूर्वं ग्रामे दर्शनकार्यक्रमः समाप्तः। मध्याह्ने भोजनानन्तरं विश्रान्तिसमये सर्वेश्वरः ग्रामप्रमुखम् उद्दिश्य, भवतः ग्रामे कवयः सन्ति चेत् वदतु, तेषां यथाशक्ति साहाय्यं कर्तुम् इच्छामि इति उक्तवान्। स्वामिन्, अस्माकं ग्रामे द्वित्राः कवयः सन्ति। सामान्यतः शताधिकाः साहित्यासक्ताः सन्ति। ते सर्वेपि भवता सह सम्भाषणं कर्तुम् आसक्ताः सन्ति। तदर्थम् एकां चर्चागोष्ठीम् आयोजयाम वा इति उत्साहेन पृष्टवान् ग्रामप्रमुखः। चर्चागोष्ठी आयोजिता चेत् तत्र केचन एव जनाः भागं स्वीकर्तुं शक्नुवन्ति। बहुजनाः मां द्रष्टुम् इच्छन्ति खलु? तर्हि एकां सभाम् एव आयोजयतु। अहं प्रवचनं करोमि। समस्याः सन्ति चेत् स्वस्य नाम समस्यां च कागदे लिखित्वा यच्छन्तु इति भवान् सभायां सूचयतु। तदा तेषां पृथक् परिशीलनं कर्तुं शक्यते इति उक्तवान् सर्वेश्वरः।
एषा वार्ता उद्घोषणद्वारा ग्रामे सर्वत्र प्रसारिता। सभां प्रति जनाः गणशः समागतवन्तः। सर्वेश्वरः बहु उत्तमं भाषणं दत्तवान्। जनाः करताडनद्वारा सन्तोषं प्रदर्शितवन्तः। सभायाः अनन्तरं वित्राः, कवयः, केचन साहित्याभिमानिनः च सर्वेश्वरेण सह वैयक्तिकरूपेण सम्भाषणं कृतवन्तः। तेषां साहाय्यार्थं ग्रामे ग्रन्थालयनिर्माणं करिष्यामि इति वचनं दत्तवान् सर्वेश्वरः। तथा आगतेषु कलाधरः न आसीत् इति विषयः ग्रामप्रमुखेन अवलोकितः। सर्वेश्वरेण मेलितुं प्रयत्नः अपि तेन न कृतः इति ज्ञातं तेन प्रमुखेण। कलाधरस्य तस्य कवितायाः च विषये ग्रामप्रमुखस्य विशेषप्रीतिः आसीत्। एकदा एतौ द्वौ मिलतः चेत् वरम् इति उद्देशेन कलाधरम् आह्वातुं कञ्चित् जनं प्रेषितवान् ग्रामप्रमुखः। परन्तु कलाधरः मम समयः नास्ति इति उक्त्वा तं प्रतिप्रेषितवान्। सर्वेश्वरः विजयपुरं प्रत्यागतवान्। कानिचन दिनानि अतीतानि। गच्छता कालेन सर्वेश्वरस्य मनसि कापि असन्तृप्तिः उद्भूता। ऐहिकसुखादिकं तस्य सन्तोषाय न अभवत्। अन्ते सः आस्थानपदवीं परित्यज्य स्वसम्पत्तिं सर्वां पुत्रेभ्यः दत्त्वा वने एकम् आश्रमं निर्माय पत्न्या सह वानप्रस्थजीवनम् आरब्धवान्। एषः विषयः कलाधरेण ज्ञातः। अनन्तरदिने एव सः स्वकाव्यानि स्वीकृत्य सर्वेश्वरं द्रष्टुं प्रस्थितः। अरण्ये गमनं बहु कष्टकरम् आसीत्। तथापि तानि कष्टानि सोढ्वा सर्वेश्वरेण मिलितवान् कलाधरः। तदा आश्रमे सर्वेश्वरः, तस्य पत्नी च आस्ताम्। तयोः सेवार्थम् एकः परिचारकः, एका परिचारिका च आसीत्। तस्मिन् समये तौ द्वौ समीपस्थं सरोवरं गतवन्तौ आस्ताम्। कलाधरः यस्मिन् समये आश्रमं प्रविष्टवान् तस्मिन् समये सर्वेश्वरः पत्नीं भागवतपुराणं कथयन् आसीत्। सा अपि अत्यन्तं भक्त्या नेत्रे निमील्य श्रुतवती। भवतः मुखात् एतस्य पुराणस्य श्रवणभाग्यं मया प्राप्तं यत् तत् मम पूर्वजन्मनः पुण्यस्य फलम् इति उक्तवती। न केवलं मम मुखात्, अपि तु यस्य कस्यचित् अपि मुखात् एतत् श्रुतं चेत् अपि दिव्यानुभवः एव प्राप्यते। यदा अहम् एतादृशं काव्यं रचयिष्यामि तदा एव अहं वास्तविकः कविः भविष्यामि इति उक्तवान् सर्वेश्वरः। भवतः वचनं न निराकुर्वन् अस्मि अहम्, परन्तु भवान् इदानीम् एव महाकाव्यसमं काव्यं रचितवान् अस्ति इति मम अभिप्रायः इति अनुक्षणम् उक्तवान् तत्र उपस्थितः कलाधरः। तदा सर्वेश्वरः कलाधरं दृष्ट्वा तस्य पूर्वोत्तरं विचार्य आत्मना लिखितेषु काव्येषु कानिचन पद्यानि पठतु इति उक्तवान्। कलाधरः कांश्चन श्लोकान् पठितवान्। कलाधरस्य पद्यानि श्रद्धया श्रुत्वा भवान् वस्तुतः सरस्वत्याः पुत्रः एव, परन्तु भवतः पद्येषु कुत्रचित् अल्पाः व्याकरणदोषाः दृश्यन्ते। तेषां निवारणम् अपि सुकरम् एव अस्ति। तान् दोषान् यदि भवान् न निवारयति तर्हि भवतः काव्यं दूषितं भावयेयुः पण्डिताः इति उक्तवान्। स्वामिन्, एतानि पद्यानि भवता पूर्वम् एव पठितानि आसन्। तदा एव भवान् अत्रत्यान् व्याकरणदोषान् किमर्थं न दर्शितवान् इति पृष्टवान् कलाधरः। मया एतानि कुत्र पठितानि इति आश्चर्येण पृष्टवान् सर्वेश्वरः। तदा कलाधरः प्रवृत्तं सर्वं निवेदितवान्। सर्वं श्रुत्वा सर्वेश्वरः, भोः,
तस्मिन् दिने भवतः पद्यानि मम शिष्यः पठितवान्। मया तानि न पठितानि एव। तस्मिन् दिने भवान् मम अभिप्रायं प्रार्थितवान्। भवान् मां द्रष्टुम् एव यदि इष्टवान् स्यात् तर्हि सम्यक् अभविष्यत्। आवां द्वौ परस्परं सम्भाषितवन्तौ स्याव इति उक्तवान्। एतत् श्रुत्वा कलाधरः हसन्, कविता एव वस्तुतः मम परिचयं कारयेत् इति चिन्तितम् आसीत् मया। तानि पठित्वा निश्चयेन भवान् माम् आह्वयते इति मम निर्णयः आसीत्। तस्मिन् दिने सम्यक् अस्ति इति अभिप्रायं भवान् प्रकटितवान्। अद्य मम दोषान् दर्शितवान् अस्ति। तस्य दिनस्य अभिप्रायश्रवणात् यावान् सन्तोषः जातः ततोऽपि अधिकः सन्तोषः जातः अस्ति अद्य। कृपया कानिचन दिनानि भवतोः सेवां कर्तुम् अवकाशं ददातु। एषा एव मम प्रार्थना इति उक्तवान्। वेतालः कथां श्रावयित्वा, राजन्, बहुभिः महाकविभिः पण्डितैः च श्लाघितः अस्ति कलाधरः, परन्तु तस्य व्यवहारः तु आश्चर्यकरः, अर्थरहितः, आत्मगौरवविरुद्धः च भासते खलु। सर्वेश्वरः यदा देशपर्यटनार्थम् आगतवान् आसीत् तदा ग्रामप्रमुखेण आहूतः अपि कलाधरः तम् अवकाशं निराकृतवान्। तादृशः कलाधरः यदा ज्ञातवान् यत् सर्वेश्वरः वने वानप्रस्थजीवनं कुर्वन् अस्ति इति, तदा महता कष्टेन अरण्यगमनस्य कष्टानि अपरिगणयन् तं द्रष्टुं गतवान् इत्येतत् किं न चित्रम्? अपि च सर्वेश्वरस्य सेवां कर्तुम् अवकाशम् अपि प्रार्थितवान् सः। एतत् सर्वम् अवलोकयामः चेत् न भासते किं सः मूर्खः इति? एतेषां सन्देहानां परिहारः यदि जानन् अपि भवान् न वदति तर्हि भवतः शिरः सहस्रधा भग्नं भविष्यति इति उक्तवान्। तदा त्रिविक्रमः कलाधरः यदा सर्वेश्वरं द्रष्टुं विजयपुरं गतवान् तदा सः चिन्तितवान् आसीत् यत् कविताः पठित्वा सर्वेश्वरः निश्चयेन सन्दर्शनं ददाति इति। परन्तु सर्वेश्वरः सन्दर्शनम् अदत्त्वा केवलम् अभिप्रायं सूचितवान् इत्यतः ज्ञातं यत् कविताविषये सर्वेश्वरस्य आसक्तिः न्यूना जाता अस्ति इति। केवलं प्रभावकारणतः सर्वेश्वरः जनानां साहाय्यं कुर्वन् अस्ति इति कलाधरः चिन्तितवान्। कवित्वविषयं विहाय अन्यत् किमपि सर्वेश्वरतः आवश्यकं न आसीत् कलाधरस्य। अतः एव सर्वेश्वरः यदा स्वग्रामम् आगतवान् तदा अपि तं द्रष्टुं न गतवान् कलाधरः। तेन सर्वेश्वरेण सह साहित्यचर्चां केवलां कर्तुम् इष्टवान् आसीत् कलाधरः, न तु तस्य दर्शनम्। परन्तु यदा सर्वेश्वरः राजसभां परित्यज्य आश्रमवासी जातः अस्ति इति ज्ञातवान् तदा एव कलाधरेण चिन्तितं यत् तस्य दर्शनेन लाभः भविष्यति इति। अतः एव सः सर्वाणि कष्टानि सोढ्वा तस्य आश्रमं गतवान्। अनन्तरं प्रवृत्ते सम्भाषणे सर्वेश्वरः उक्तवान् यत् यदा विजयनगरं भवान् आगतः आसीत् तदा भवतः पद्यानां विषये उक्तः अभिप्रायः न मम आसीत् अपि तु मम शिष्यस्य आसीत् इति। अपि च सः कलाधरस्य काव्यस्य व्याकरणदोषान् अपि दर्शितवान्। एतेन सर्वेश्वरः कीदृशः महनीयः अस्ति इति कलाधरेण ज्ञातम्। अतः एव सः तस्य सेवां कर्तुम् अवकाशं प्रार्थितवान्। एतेन परिशीलनेन ज्ञायते यत् कलाधरः विवेचनरहितः वा आत्मगौरवहीनः वा न इति उक्तवान्।
एवं वदतः राज्ञः मौनभङ्गः यदा जातः तदा वेतालः ततः अदृश्यः भूत्वा पुनः वृक्षारोहणं कृतवान्।